शिवस्तोत्रम् योगाधीशं कामनाशं करालं गङ्गासङ्कल्क्यन्नमूर्धानमीशं जटाजूटाटोपरिक्षिप्तभावं महाकालं चन्द्रभालं नमामि। यो भूतादिः पञ्चभूतैः सिस्रक्षुः तन्मात्रात्मा कालकर्मस्वभावैः प्रहृत्येदं प्राप्य जीवत्वमीशो ब्रह्मानन्दे क्रीडते तं नमामि। स्थितौ विष्णुः सर्वजिष्णुः सुरात्मा लोकान् साधून् धर्मसेतून् बिभर्ति। ब्रह्माद्यंशेयोऽभिमानी गुणात्मा शब्दाद्यङ्गैः तं परेशं नमामि। यस्याज्ञया वायवो वान्ति लोके ज्वलयत्यग्निः सविता याति तप्यन्। शीतांशुः खेतारकासङ्ग्रहश्च प्रवर्तन्ते तं परेशं प्रपद्ये। यस्य श्वासात् सर्वधात्री धरित्री देवो वर्षत्यम्बुकालः प्रमाता। मेरुर्मध्ये भुवनानां च भर्ता तमीशानं विश्वरूपं नमामि। शिवस्तोत्रम् योगाधीशं कामनाशं करालं गङ्गासङ्कल्क्यन्नमूर्धानमीशं जटाजूटाटोपरिक्षिप्तभावं महाकालं चन्द्रभालं नमामि। यो भूतादिः पञ्चभूतैः सिस्रक्षुः तन्मात्रात्मा कालकर्मस्वभावैः प्रहृत्येदं प्राप्य जीवत्वमीशो ब्रह्मानन्दे क्रीडते तं नमामि। स्थितौ विष्णुः सर्वजिष्णुः सुरात्मा लोकान् साधून् धर्मसेतून् बिभर्ति। ब्रह्माद्यंशेयोऽभिमानी गुणात्मा शब्दाद्यङ्गैः तं परेशं नमामि। यस्याज्ञया वायवो वान्ति लोके ज्वलयत्यग्निः सविता याति तप्यन्। शीतांशुः खेतारकासङ्ग्रहश्च प्रवर्तन्ते तं परेशं प्रपद्ये। यस्य श्वासात् सर्वधात्री धरित्री देवो वर्षत्यम्बुकालः प्रमाता। मेरुर्मध्ये भुवनानां च भर्ता तमीशानं विश्वरूपं नमामि। शिवस्तोत्रम् योगाधीशं कामनाशं करालं गङ्गासङ्कल्क्यन्नमूर्धानमीशं जटाजूटाटोपरिक्षिप्तभावं महाकालं चन्द्रभालं नमामि। यो भूतादिः पञ्चभूतैः सिस्रक्षुः तन्मात्रात्मा कालकर्मस्वभावैः प्रहृत्येदं प्राप्य जीवत्वमीशो ब्रह्मानन्दे क्रीडते तं नमामि। स्थितौ विष्णुः सर्वजिष्णुः सुरात्मा लोकान् साधून् धर्मसेतून् बिभर्ति। ब्रह्माद्यंशेयोऽभिमानी गुणात्मा शब्दाद्यङ्गैः तं परेशं नमामि। यस्याज्ञया वायवो वान्ति लोके ज्वलयत्यग्निः सविता याति तप्यन्। शीतांशुः खेतारकासङ्ग्रहश्च प्रवर्तन्ते तं परेशं प्रपद्ये। यस्य श्वासात् सर्वधात्री धरित्री देवो वर्षत्यम्बुकालः प्रमाता। मेरुर्मध्ये भुवनानां च भर्ता तमीशानं विश्वरूपं नमामि। शिवस्तोत्रम् योगाधीशं कामनाशं करालं गङ्गासङ्कल्क्यन्नमूर्धानमीशं
जटाजूटाटोपरिक्षिप्तभावं महाकालं चन्द्रभालं नमामि। यो भूतादिः पञ्चभूतैः सिस्रक्षुः तन्मात्रात्मा कालकर्मस्वभावैः प्रहृत्येदं प्राप्य जीवत्वमीशो ब्रह्मानन्दे क्रीडते तं नमामि। स्थितौ विष्णुः सर्वजिष्णुः सुरात्मा लोकान् साधून् धर्मसेतून् बिभर्ति। ब्रह्माद्यंशेयोऽभिमानी गुणात्मा शब्दाद्यङ्गैः तं परेशं नमामि। यस्याज्ञया वायवो वान्ति लोके ज्वलयत्यग्निः सविता याति तप्यन्। शीतांशुः खेतारकासङ्ग्रहश्च प्रवर्तन्ते तं परेशं प्रपद्ये। यस्य श्वासात् सर्वधात्री धरित्री देवो वर्षत्यम्बुकालः प्रमाता। मेरुर्मध्ये भुवनानां च भर्ता तमीशानं विश्वरूपं नमामि। शिवस्तोत्रम्। योगाधीशं कामनाशं करालं गङ्गासङ्कल्क्यन्नमूर्धानमीशं जटाजूटाटोपरिक्षिप्तभावं महाकालं चन्द्रभालं नमामि। यो भूतादिः पञ्चभूतैः सिस्रक्षुः तन्मात्रात्मा कालकर्मस्वभावैः प्रहृत्येदं प्राप्य जीवत्वमीशो ब्रह्मानन्दे क्रीडते तं नमामि। स्थितौ विष्णुः सर्वजिष्णुः सुरात्मा लोकान् साधून् धर्मसेतून् बिभर्ति। ब्रह्माद्यंशेयोऽभिमानी गुणात्मा शब्दाद्यङ्गैः तं परेशं नमामि। यस्याज्ञया वायवो वान्ति लोके ज्वलयत्यग्निः सविता याति तप्यन्। शीतांशुः खेतारकासङ्ग्रहश्च प्रवर्तन्ते तं परेशं प्रपद्ये। यस्य श्वासात् सर्वधात्री धरित्री देवो वर्षत्यम्बुकालः प्रमाता। मेरुर्मध्ये भुवनानां च भर्ता तमीशानं विश्वरूपं नमामि। शिवस्तोत्रम्। योगाधीशं कामनाशं करालं गङ्गासङ्कल्क्यन्नमूर्धानमीशं जटाजूटाटोपरिक्षिप्तभावं महाकालं चन्द्रभालं नमामि। यो भूतादिः पञ्चभूतैः सिस्रक्षुः तन्मात्रात्मा कालकर्मस्वभावैः प्रहृत्येदं प्राप्य जीवत्वमीशो ब्रह्मानन्दे क्रीडते तं नमामि। स्थितौ विष्णुः सर्वजिष्णुः सुरात्मा लोकान् साधून् धर्मसेतून् बिभर्ति। ब्रह्माद्यंशेयोऽभिमानी गुणात्मा शब्दाद्यङ्गैः तं परेशं नमामि। यस्याज्ञया वायवो वान्ति लोके ज्वलयत्यग्निः सविता याति तप्यन्। शीतांशुः खेतारकासङ्ग्रहश्च प्रवर्तन्ते तं परेशं प्रपद्ये। यस्य श्वासात् सर्वधात्री धरित्री देवो वर्षत्यम्बुकालः प्रमाता। मेरुर्मध्ये भुवनानां च भर्ता तमीशानं विश्वरूपं नमामि। शिवस्तोत्रम्। योगाधीशं कामनाशं करालं गङ्गासङ्कल्क्यन्नमूर्धानमीशं जटाजूटाटोपरिक्षिप्तभावं महाकालं चन्द्रभालं नमामि।
यो भूतादिः पञ्चभूतैः सिस्रक्षुः तन्मात्रात्मा कालकर्मस्वभावैः प्रहृत्येदं प्राप्य जीवत्वमीशो ब्रह्मानन्दे क्रीडते तं नमामि। स्थितौ विष्णुः सर्वजिष्णुः सुरात्मा लोकान् साधून् धर्मसेतून् बिभर्ति। ब्रह्माद्यंशेयोऽभिमानी गुणात्मा शब्दाद्यङ्गैः तं परेशं नमामि। यस्याज्ञया वायवो वान्ति लोके ज्वलयत्यग्निः सविता याति तप्यन्। शीतांशुः खेतारकासङ्ग्रहश्च प्रवर्तन्ते तं परेशं प्रपद्ये। यस्य श्वासात् सर्वधात्री धरित्री देवो वर्षत्यम्बुकालः प्रमाता। मेरुर्मध्ये भुवनानां च भर्ता तमीशानं विश्वरूपं नमामि। शिवस्तोत्रम्। योगाधीशं कामनाशं करालं गङ्गासङ्कल्क्यन्नमूर्धानमीशं जटाजूटाटोपरिक्षिप्तभावं महाकालं चन्द्रभालं नमामि। यो भूतादिः पञ्चभूतैः सिस्रक्षुः तन्मात्रात्मा कालकर्मस्वभावैः प्रहृत्येदं प्राप्य जीवत्वमीशो ब्रह्मानन्दे क्रीडते तं नमामि। स्थितौ विष्णुः सर्वजिष्णुः सुरात्मा लोकान् साधून् धर्मसेतून् बिभर्ति। ब्रह्माद्यंशेयोऽभिमानी गुणात्मा शब्दाद्यङ्गैः तं परेशं नमामि। यस्याज्ञया वायवो वान्ति लोके ज्वलयत्यग्निः सविता याति तप्यन्। शीतांशुः खेतारकासङ्ग्रहश्च प्रवर्तन्ते तं परेशं प्रपद्ये। यस्य श्वासात् सर्वधात्री धरित्री देवो वर्षत्यम्बुकालः प्रमाता। मेरुर्मध्ये भुवनानां च भर्ता तमीशानं विश्वरूपं नमामि। शिवस्तोत्रम्। योगाधीशं कामनाशं करालं गङ्गासङ्कल्क्यन्नमूर्धानमीशं जटाजूटाटोपरिक्षिप्तभावं महाकालं चन्द्रभालं नमामि। यो भूतादिः पञ्चभूतैः सिस्रक्षुः तन्मात्रात्मा कालकर्मस्वभावैः प्रहृत्येदं प्राप्य जीवत्वमीशो ब्रह्मानन्दे क्रीडते तं नमामि। स्थितौ विष्णुः सर्वजिष्णुः सुरात्मा लोकान् साधून् धर्मसेतून् बिभर्ति। ब्रह्माद्यंशेयोऽभिमानी गुणात्मा शब्दाद्यङ्गैः तं परेशं नमामि। यस्याज्ञया वायवो वान्ति लोके ज्वलयत्यग्निः सविता याति तप्यन्। शीतांशुः खेतारकासङ्ग्रहश्च प्रवर्तन्ते तं परेशं प्रपद्ये। यस्य श्वासात् सर्वधात्री धरित्री देवो वर्षत्यम्बुकालः प्रमाता। मेरुर्मध्ये भुवनानां च भर्ता तमीशानं विश्वरूपं नमामि। शिवस्तोत्रम्। योगाधीशं कामनाशं करालं गङ्गासङ्कल्क्यन्नमूर्धानमीशं जटाजूटाटोपरिक्षिप्तभावं महाकालं चन्द्रभालं नमामि। यो भूतादिः पञ्चभूतैः सिस्रक्षुः तन्मात्रात्मा कालकर्मस्वभावैः प्रहृत्य
प्रहृत्येदं प्राप्य जीवत्वमीशो ब्रह्मानन्दे क्रीडते तं नमामि। स्थितौ विष्णुः सर्वजिष्णुः सुरात्मा लोकान् साधून् धर्मसेतून् बिभर्ति। ब्रह्माद्यंशेयोऽभिमानी गुणात्मा शब्दाद्यङ्गैः तं परेशं नमामि। यस्याज्ञया वायवो वान्ति लोके ज्वलयत्यग्निः सविता याति तप्यन्। शीतांशुः खेतारकासङ्ग्रहश्च प्रवर्तन्ते तं परेशं प्रपद्ये। यस्य श्वासात् सर्वधात्री धरित्री देवो वर्षत्यम्बुकालः प्रमाता। मेरुर्मध्ये भुवनानां च भर्ता तमीशानं विश्वरूपं नमामि। शिवस्तोत्रम्। योगाधीशं कामनाशं करालं गङ्गासङ्कल्क्यन्नमूर्धानमीशं जटाजूटाटोपरिक्षिप्तभावं महाकालं चन्द्रभालं नमामि। यो भूतादिः पञ्चभूतैः सिस्रक्षुः तन्मात्रात्मा कालकर्मस्वभावैः। प्रहृत्येदं प्राप्य जीवत्वमीशो ब्रह्मानन्दे क्रीडते तं नमामि। स्थितौ विष्णुः सर्वजिष्णुः सुरात्मा लोकान् साधून् धर्मसेतून् बिभर्ति। ब्रह्माद्यंशेयोऽभिमानी गुणात्मा शब्दाद्यङ्गैः तं परेशं नमामि। यस्याज्ञया वायवो वान्ति लोके ज्वलयत्यग्निः सविता याति तप्यन्। शीतांशुः खेतारकासङ्ग्रहश्च प्रवर्तन्ते तं परेशं प्रपद्ये। यस्य श्वासात् सर्वधात्री धरित्री देवो वर्षत्यम्बुकालः प्रमाता। मेरुर्मध्ये भुवनानां च भर्ता तमीशानं विश्वरूपं नमामि। शिवस्तोत्रम्। योगाधीशं कामनाशं करालं गङ्गासङ्कल्क्यन्नमूर्धानमीशं जटाजूटाटोपरिक्षिप्तभावं महाकालं चन्द्रभालं नमामि। यो भूतादिः पञ्चभूतैः सिस्रक्षुः तन्मात्रात्मा कालकर्मस्वभावैः। प्रहृत्येदं प्राप्य जीवत्वमीशो ब्रह्मानन्दे क्रीडते तं नमामि। स्थितौ विष्णुः सर्वजिष्णुः सुरात्मा लोकान् साधून् धर्मसेतून् बिभर्ति। ब्रह्माद्यंशेयोऽभिमानी गुणात्मा शब्दाद्यङ्गैः तं परेशं नमामि। यस्याज्ञया वायवो वान्ति लोके ज्वलयत्यग्निः सविता याति तप्यन्। शीतांशुः खेतारकासङ्ग्रहश्च प्रवर्तन्ते तं परेशं प्रपद्ये। यस्य श्वासात् सर्वधात्री धरित्री देवो वर्षत्यम्बुकालः प्रमाता। मेरुर्मध्ये भुवनानां च भर्ता तमीशानं विश्वरूपं नमामि। शिवस्तोत्रम्। योगाधीशं कामनाशं करालं गङ्गासङ्कल्क्यन्नमूर्धानमीशं जटाजूटाटोपरिक्षिप्तभावं महाकालं चन्द्रभालं नमामि। यो भूतादिः पञ्चभूतैः सिस्रक्षुः तन्मात्रात्मा कालकर्मस्वभावैः। प्रहृत्येदं प्राप्य जीवत्वमीशो ब्रह्मानन्दे क्रीडते तं नमामि।
स्थितौ विष्णुः सर्वजिष्णुः सुरात्मा लोकान् साधून् धर्मसेतून् बिभर्ति ब्रह्माद्यंशेयोऽभिमानी गुणात्मा शब्दाद्यङ्गैः तं परेशं नमामि यस्याज्ञया वायवो वान्ति लोके ज्वलयत्यग्निः सविता याति तप्यन् शीतांशुः खेतारकासङ्ग्रहश्च प्रवर्तन्ते तं परेशं प्रपद्ये यस्य श्वासात् सर्वधात्री धरित्री देवो वर्षत्यम्बुकालः प्रमाता मेरुर्मध्ये भुवनानां च भर्ता तमीशानं विश्वरूपं नमामि